ठीक है। गणपती बाप्पा मोरया. छान येते. दिसते का? हो हो. श्री गणेशाय नमः. श्री गणपती अथर्वशीर्ष. ओम श्री गणेशाय नमः. श्री सरस्वत्यै नमः. श्री गुरुभ्याय नमः. श्री गणेशाय नमः. श्री गणपती अथर्वशीर्ष. शांती मंत्र. ओम भद्रं कर्णेभिः शृणुयाम देवाः. भद्रं पश्येमाक्षभिर्यजत्रः. स्थिरैरङ्गैस्तुष्ट्वां स्तुष्णुभिः व्यशं देवहितं यदायुः. ॐ स्वस्ति नो इन्द्रो वृद्धश्रवाः. स्वस्ति नः पूषा विश्ववेदाः. स्वस्ति नस्ताक्षो अरिष्टनेभिः. स्वस्ति नो बृहस्पतिर्दधातु. ओम शांति शांति शांति. ओम नमस्ते गणपते. त्वमेव प्रत्यक्षं तत्त्वमसि. त्वमेव केवलं कर्तासि. त्वमेव केवलं धर्तासि. त्वमेव केवलं हर्तासि. त्वमेव सर्वं खलविदं ब्रह्मासि. त्वं साक्षात् आत्मासि नित्यम्. वृत्तं वच्मि सत्यं वच्मि. अवत्वं वाम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणास्तात् चोद्धार्तात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः. त्वम् आनन्दमयस्त्वं ब्रह्ममयः. त्वं सच्चिदानन्दद्वितीयोऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वै जगदिदं तत्त्वो जायते. सर्वै जगदिदं तत्त्वतिष्ठति. सर्वै जगदिदं त्वयि लयमिष्यति. सर्वै जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभाः. त्वयि चत्वारि वाक्पदानि. त्वं गुणत्रयातीतः. त्वं देहत्रयातीतः. त्वं कालत्रयातीतः. त्वमूलाधारस्थितोऽसि नित्यं. त्वं शक्तित्रयात्मकः. त्वां योगिनो ध्यायति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम्. गणादिं पूर्वमुच्चार वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दूलसितं तारेण रुद्रम्. एतत्तव मनुस्वरूपं. गकारः पूर्वरूपम्. अकारो मध्यमरूपम्. अनुस्वारः शान्तरूपं. बिन्दुरुत्तररूपं. नादः सन्धानं संहिता संधिः. शेषा गणेश विद्या कनक ऋषिः. निश्रुत गायत्री छन्दः. गणपतिर्देवता. ओम गं गणपते नमः. एकदन्ताय विधीमहे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्. एकदन्तै चतुर्हस्तं पाशाङ्कुशधारिणं हृदय च वरदं हस्तै बिभ्रामं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवै जगत्कारणमुच्युतम् अभिर्भूतै च सृष्ट्यादौ प्रकृतिः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रात्पतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशेय शिवसुताय श्रीवरदमूर्तये नमो नमः.
ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगिदं त्वत्तो जायते सर्वं जगिदं त्वत्तस्तिष्ठति सर्वं जगिदं त्वयिलयमेष्यति सर्वं जगिदं त्वयि वृत्तेति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वं इन्द्रः त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरों गणादिं पूर्वमुच्चार्यं वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत् तव मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणेकऋषिः निच्छ्रुतगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तावाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एयं ध्यायन्ति नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय कदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण। जय श्री कृष्ण ते घ्या। जय श्री कृष्ण। ओम नमस्ते गणपतये तमेव प्रत्येव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवद्वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमो शिष्यम् अवपश्चात्ताम् अवपुरस्तात् अवोत्तरत्तात् अवदक्षिणात्तात् अवचोदर्वतात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्
त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वै जगति तत्त्वो जायते सर्वै जगदिदं तत्सतिष्ठति सर्वै जगदिदं त्वयि तं लयमेष्यति सर्वै जगदिं त्वयि प्रलयो नभः त्वं चत्वारो वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं पित्रयात्मकः त्वं मा त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्वस्वरो गणादिं पूर्वमूर्चाय वर्णादिं तदनन्तरम् अनुस्वार परन्तरः रूपम् अनुस्वारश्चान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्नानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। ताई तुमचा आवाज येत नाही. एतत्त्वमनुस्वरूपं गुणाकारं पूर्वरूपम् अकौमध्यरूपं निर्चायिनः। ओम गणपते एकदन्ताय विद्महे तन्नो दन्ती प्रचोदयात् गणादिं पूर्वमुच्चाय वर्णादिनन्तरम् एकदन्तै चतुर्हस्तं पाशमकुशधारिणं हृदये च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पणकर्णकं रक्तवाससं रक्तगन्धानुलिप्तिकां रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन दैवै जगत्कारणमच्युतम् अविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाय वरः। नमो वातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदरा एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण। जय श्री कृष्ण ताई. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मास्मि त्वं साक्षादात्मासि नित्यम् ऋत्वं वच्मि सत्यं वच्मि अवतं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवतरोत्तात् अवदक्षिणतात् अवचोर्ध्वतात् अवधरतात् सर्वतों पाहि पाहि समन्तात् तं वाङ्मयस्त्वं चिन्मयं त्वं आनन्दमयं त्वम् आनन्दमयं सत्त्वं ब्रह्मामयं त्वं सच्चिदानन्ददितेसि त्वं प्रत्यक्षं ब्रह्मास्मि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वे जगदिदं तत्त्वजायते सर्वे जगदिदं तत्त्वतिष्ठति सर्वे जगदिदं त्वयि लयमेष्यति सर्वे जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलनभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलधारो स्थितोऽसि नित्यं तं शक्तित्रयात्मकं तं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्म त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायु तं सूर्यस्तं चन्द्रमासस्त्वं ब्रह्म भूर्भुवस्वरो स्वरं गणादिं पूर्वमुच्चार्य वर्णादि तदनन्तरम्
अनुस्वारः परतरः अर्धेनन्दुलसितं तारेण रुद्धम एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकार मध्यम रूपम् अनुस्वार शान्तरूपं बिन्दुतरुतं नादसन्धानं संहिता संधि शेषा गणेश विद्या गणकऋषि निच्युत्रि गायति छन्दः गाये गणपतिर्देवता ॐ गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशाङ्कुशं धारिणीं रुद्रं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिन देवये जगत्कारणमुच्यतम् अविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमः प्रथमपते प्रमथपते नमस्तुते लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ताई घेताय का? हो हो. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं वृतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाद्धरातात् सर्वतो मां पाहि पाहि समन्तात् तं वाग्मयस्वं चिन्मयः तमानन्दमयस्वं ब्रह्ममया तं सचिदानन्दादितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं तत्त्वैलमेष्यति सर्वं जगदिदं त्वयि प्रत्येति तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम घनादिपूरमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत् मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता संधिः सैषा गणेश विद्या गणक ऋषिः निश्रुत गायत्री छन्दः गणपतिर्देवता ओम गणपते नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ओम एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वर्धं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कार भक्तानुकम्पिनं म्हणा, तुम्ही म्हणा ताई. भक्तानुपिनं देवम् अजगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिना वरः। नमः व्रातपतये नमः गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। सॉरी दादा, माझं अनम्यूट होतं, लक्षात नाही आलं.
ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं त्वत्तो जायते सर्वं जगदितं तत्त्वस्तिष्ठति सर्वं जगदितं त्वयि लयमेष्यति सर्वं जगदितं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादीं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निश्रुत गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जयश्री ताई. दादा हा घेताय का? पुढच्याला घ्या ना, मी बरं. नंतर घेते, नंतरच बर बर चालेल चालेल. शिवमाला ताई. हो, जय श्रीकृष्ण दादा. जय श्री कृष्ण ताई घ्या. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमं शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तिष्ठति सर्वं जगदिदं त्वयि लय्यमेष्यते सर्वं जगदिदं त्वयि पत्येति त्वं भूमिरापो नलो नीलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरम्
गणादिं पूर्वमुच्चार्यं वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारणरुद्वं यतत्वमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वाराष्टान्त्यरूपम् बिन्दुरुत्तरूपम् नादसन्धानं सहिता सन्धिः सैषा गणेश विद्या गणकऋषि निचृत्य गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ओम एकदन्ताय चतुर्हस्तं पाशं कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणं शकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकंपिनं देवं जगत्कारमच्युतम् अविर्भूतं च सृष्ट्याजो प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। श्रीवरद ओम ओम नमस्ते गणपतये त्वमेव प्रत्यक्ष तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं मृत्युं वश्चिं सत्यं वश्चिं अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्मयस्तं चिन्मयः त्वं नन्दमयास्त्वं ब्रह्ममः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं तत्तो जायते सर्वं जगदितं तत्त्वतिष्ठति सर्वं जगदितं तयि लयमैषति सर्वं जगदितं तयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्प्रदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारा स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्त्रं ब्रह्मभूर्भुवस्वरं गणादिं पूर्वमुच्चार वर्णादि तदनन्तरं गणादि पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परन्तर अर्धेन्दुलसीतं तारेण मृद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वाराश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धि शैषा गणकऋषि विद्या गणकऋषि निचृत् गायत्री छन्दः गणपतिर्देवता ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशुमकुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं दैवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनावरः। नमो व्रातपताय नमो गणपते नमः प्रमथपते नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशीने शिव शिवाय वरदमूर्तये नमो नमः। जय श्री कृष्ण दादा. हाँ ताई घ्या. जय श्री कृष्ण. ओम नमस्ते गणपते
तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव केवलं खल्विन्दं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यम् वृत्तं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अपुरस्तातात् अवोत्तरातात् अवदक्षिणातात् अवचोधार्तात् अवधातारातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वं नन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगति तन्तत्त्वो जायते सर्वं जगति तन्तत्त्व तिष्ठति सर्वं जगति तन्त्वयि लयमेष्यति सर्वं जगति तन्त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं वृत्तं वच्मि सत्यं त्वं हम योगिनो शक्तित्रयात्मकः ध्यायन्ति। येताय का त्वं ताई? शक्तित्रयात्मकः हाँ नाही म्हणते त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरम् अर्धेन्दललितं तारेण वृद्धम् एतत्तवमनरूपम् गकार पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार चित्तरूपम् बिन्दुरुत्तरूपं नादसन्धानं संहिता संधिः सैषा श्री गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता ओं गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्ताय चतुर्हस्तं पाशकुशं धारिणं हृदयं च वरदं हस्तबिभ्राणमुषकध्वजनं रक्तं लम्बोदरं शूपकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पीं देवैं जगत्कारं चित्तम् आविर्भूतं च सृष्टियादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लंबोदरे कदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं हरतासि त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमौशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्व तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि
त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परन्तरः अर्धेन्दुलसीतं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धिः शेषा गणेशविद्या गणकऋषिः निःसृत गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमकुशधारिणं मृदं च वरदं हस्तैर्बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतिः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण. जय श्री कृष्ण ताई. एकच मिनिट राहिला, मी परत मीटिंग सुरू करतो आणि सगळ्यांनी या. बरेच साधक दिसत नाहीयेत, पण ज्यांना म्हणायचं त्यांनी हँड रेज करा आणि जे नसतील आले त्यांना मी त्यावेळेला मी